सिंह विरिञ्जगीत अञ्जस्थितम्यनुगृणन् गुणविप्रमुक्तो दुर्गाणि ते पदयुगालय हंससङ्गा बालस्य नेकचरणं पितरौ नृसिंहानार्थस्य चादनमुदन्यते मज्जरो नौत्तप्तस्य तत्कृतिविधिर् य इकाञ्छसेष्टं तावद्विभो तनुभृतां तदुपेक्षितानां यस्मिन् यतो यर्कितेन स यस्य यस्मात् यस्मै यथा विन्दयस्तपरपरो वा भावकरोति विकरोति पृथक्स्वभावा सञ्जोदितस्तदविरं भवदस्वरूपं मायामनस्यति कर्ममयं बलीय कालेन जोदितगुणानुमदेन पुंसा छन्दोमयं यत जजापित षोडशारं संसारचक्रम् अजकोदितरेभ्युदन्या तत्त्वं कि नित्यभिदात्मगुणस्वधाम्ना कालो वशीकृतविसृज्य विसर्गशक्तिर्चक्रे विसृष्टमदेश्वर षोडशारे निष्पीड्यमानं प्रदर्श विभो प्रपन्नं दृष्ट्वा मयादिवि विभो अखिलधिष्ण्यमानाम् आयुश्रियो विभव इत्यभियाञ्जनोऽयं येऽस्मत्विदो कुपितमास विजृम्भितभ्यो विस्फुर्जितेन लुलिता सदुदे निरस्तां तस्मादमूस्तनुकृतां महमाशिषोज्ञा आयुश्रियं विभो मैन्द्रियमाविरिञ्चाद न इच्छामि ते विनुलितानुरुविक्रमेण देवताया लीलाकलासौनसिंह विरिञ्जगीत अञ्जस्थितम्यनुगृणन् गुणविप्रमुक्तो दुर्गाणि ते पदयुगालय हंससङ्गा बालस्य नेकचरणं पितरौ नृसिंहानार्थस्य चादनमुदन्यते मज्जरो नौत्तप्तस्य तत्कृतिविधिर् य इकाञ्छसेष्टं तावद्विभो तनुभृतां तदुपेक्षितानां यस्मिन् यतो यर्कितेन स यस्य यस्मात् यस्मै यथा विन्दयस्तपरपरो वा भावकरोति विकरोति पृथक्स्वभावा सञ्जोदितस्तदविरं भवदस्वरूपं मायामनस्यति कर्ममयं बलीय कालेन जोदितगुणानुमदेन पुंसा छन्दोमयं यत जजापित षोडशारं संसारचक्रम् अजकोदितरेभ्युदन्या तत्त्वं कि नित्यभिदात्मगुणस्वधाम्ना कालो वशीकृतविसृज्य विसर्गशक्तिर्चक्रे विसृष्टमदेश्वर षोडशारे निष्पीड्यमानं प्रदर्श विभो प्रपन्नं दृष्ट्वा मयादिवि विभो अखिलधिष्ण्यमानाम् आयुश्रियो विभव इत्यभियाञ्जनोऽयं येऽस्मत्विदो कुपितमास विजृम्भितभ्यो विस्फुर्जितेन लुलिता सदुदे निरस्तां तस्मादमूस्तनुकृतां महमाशिषोज्ञा आयुश्रियं विभो मैन्द्रियमाविरिञ्चाद न इच्छामि ते